श्री शनि स्तोत्रम्। ओम शनैश्चरः स्वधाकारी छाया भूसूर्यनंदनः मार्तंडजो यमः शौरिः पंगुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशे स्थानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च सूर्यपुत्रः शनिः श्यामो मंदो मंदः शनैश्चरः छाया गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसंचारी दीर्घवासी शुभाक्षरः। एतानि शनि नामानि यः पठेत् प्रयतो नरः तस्याष्टम गतोऽप्येष भवेदेकादशस्तवात्। शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम्। प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनेः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुस्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम् नमस्ते सर्वभक्षाय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः मर्त्यलोके भवान् प्रीतः संसारजनतारकः। कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद्भस्मी भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशे चैव तस्य श्रेयः करोत्यलम्। अन्नं खड्गं च यद्दत्तं राहवे शुभफलप्रदम्। पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्। कृमिकीटपतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च ह्यन्नं वस्त्रं च तापयेत्। सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात्। एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम्। अस्य स्तोत्रस्य माहात्म्य द्राहुत्पीडा विनश्यति। रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः अबाहुश्चान्तरिक्षस्थः स राहुः प्रियतां मम। श्रीकेतुस्तोत्रम्। संहिकेयो धूमनाम दीर्घांगो बहुरूपवान् स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तमः। केतूनां चारुनामानि कथितानि मया तव केतुप्रीतिकरण्याहु पुत्रसम्पत्प्रदानि च। नवग्रहाणामेते वै स्तवाः सर्वे निरूपिता पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः। नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विजा। धनं धान्यं धरान् धर्मं कीर्तिर्मायुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्दे नदिमुत्तमाम्। अन्तकाले च गङ्गायां मरणं ददते ध्रुवं। दुःस्वप्ननाशनाः सर्वे जातिश्रेष्ठप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः। श्रीनवग्रहस्तोत्रम्। भासवान् मे भासयेत् तत्त्वं
चन्द्रश्चाहलात्कृत् भवेत्। मङ्गलो मङ्गलं दद्यात् बुधस्य बुधतां दिशेत्। गुरुर्मे गुरुतां दद्यात् कविश्च कवितां दिशेत्। शनिश्च सम्प्रापयतु केतुः केतुं जयेर्पयेत्। राहुर्मे राहेद्रोगं ग्रहा सन्तु करग्रहा। नवं नवं ममैश्वर्यं दिशन्त्वेति नवग्रहा। शनिदिनमणिः सूनो येनैकगुणसन्मणे। अरिष्टं हरिमेभीष्टं कुरु मां कुरु सङ्कटम्। ॐ शनैश्चरः स्वधाकारी छायाभूसूर्यनन्दनः। मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः। ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः। द्वादशे स्थानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च। सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः। छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान्। एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः। एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्तवात्। शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम्। प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनेः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः। इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुस्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम्। नमस्ते सर्वभक्षाय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः। मर्त्यलोके भवान् प्रीतः संसारजनतारकः। कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद्भस्मी भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः। क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशे चैव तस्य श्रेयः करोत्यलम्। अन्नं खड्गं च यद्दत्तं राहवे शुभफलप्रदम्। पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्। कृमिकीटपतङ्गेषु चरन्तं सचराचरं। गोदानं भूमिदानं च ह्यन्नं वस्त्रं च तापयेत्। सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात्। एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम्। अस्य स्तोत्रस्य माहात्म्यं द्राहुत्पीडा विनश्यति। रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः। अबाहुश्चान्तरिक्षस्थः स राहुः प्रियतां मम। श्रीकेतुस्तोत्रम्। संहिकेयो धूमनाम दीर्घाङ्गो बहुरूपवान्। स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः। शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तमः। केतूनां चारुनामानि कथितानि मया तव। केतुप्रीतिकरण्याहु पुत्रसम्पत्प्रदानि च। नवग्रहाणामेते वै स्तवाः सर्वे निरूपिता। पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः। नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः। प्रदक्षिणाः ग्रहास्तस्य
सूर्यचन्द्रादयो द्विजा धनं धान्यं धरान् धर्मं कीर्तिर्मायुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्दे नदीमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददति ध्रुवं दुःस्वप्ननाशनाः सर्वे जातिश्रेष्ठप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः श्रीनवग्रहस्तोत्रम् भासवान् मे भासयेत्तत्त्वं चन्द्रश्चाहलात्कृत् भवेत् मङ्गलो मङ्गलं दद्यात् बुधस्य बुधतां दिशेत् गुरुर्मे गुरुतां दद्यात् कविश्च कवितां दिशेत् शनिश्च सम्प्रापयतु केतुः केतुं जयेर्पयेत् राहुर्मे राहेद्रोगं ग्रहा सन्तु करग्रहा नवं नवं ममैश्वर्यं दिशन्त्वेति नवग्रहा शनिदिनमणिः सूनो येनैकगुणसन्मणे अरिष्टं हरिमेभीष्टं कुरु मां कुरु सङ्कटम् ॐ शनैश्चरः स्वधाकारी छायाभूसूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशे स्थानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्तवात् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम् प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनेः स्तवं तस्य सर्वे ग्रहा साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम् श्रीराहुस्तोत्रम् नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम् नमस्ते सर्वभक्षाय घोररूपाय वै नमः त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः मर्त्यलोके भवान् प्रीतः संसारजनतारकः कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद्भस्मी भवन्ति क्षणमात्रकम् धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशे चैव तस्य श्रेयः करोत्यलम् अन्नं खड्गं च यद्दत्तं राहवे शुभफलप्रदम् पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत् कृमिकीटपतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च ह्यन्नं वस्त्रं च तापयेत् सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम् अस्य स्तोत्रस्य माहात्म्य द्राहुत्पीडा विनश्यति रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः अबाहुश्चान्तरिक्षस्थः सराहु प्रियतां मम श्रीकेतुस्तोत्रम् संहिकेयो धूमनाम दीर्घांगो बहुरूपवान् स्कन्धरूपतनुः केतुर्
महाभीमग्रहोग्रह शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तम केतूनांचारुनामानि कथितानि मया तव केतुप्रीतिकरण्याहु पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिता पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विज धनं धान्यं धरां धर्मं कीर्तिर्मायुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्दे नतिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददते ध्रुवं दुःस्वप्ननाशनाः सर्वे जातिश्रेष्ठप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः श्रीनवग्रहस्तोत्रम् भासवान् मे भासयेत्तत्त्वं चन्द्रश्चाहलात्कृत् भवेत् मंगलो मंगलं दद्यात् बुधस्य बुधतां दिशेत् गुरुर्मे गुरुतां दद्यात् कविश्च कवितां दिशेत् शनिश्च सम्प्रापयतु केतुः केतुं जयेर्पयेत् राहुर्मे राहेद्रोगं ग्रहा सन्तु करग्रहा नवं नवं ममैश्वर्यं दिशन्त्वेति नवग्रहा शनि दिनमणिः सूनो हेनेक गुणसन्मणे अरिष्टं हरिमेभीष्टं कुरु मां कुरु संकटम् ओम शनैश्चरः स्वधाकारी छाया भूसूर्यनन्दनः मार्तण्डजो यमः शौरिः पंगुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशे स्थानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छाया गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्तवात् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम् प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनेः स्तवं तस्य सर्वे ग्रहा साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम् श्रीराहुस्तोत्रम् नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम् नमस्ते सर्वभक्षाय घोररूपाय वै नमः त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः मर्त्यलोके भवान् प्रीतः संसारजनतारकः कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद्भस्मी भवन्ति क्षणमात्रकम् धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो यमरूपो महाबलः यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशे चैव तस्य श्रेयः करोत्यलम् अन्नं खड्गं च यद्दत्तं राहवे शुभफलप्रदम् पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत् कृमिकीटपतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च ह्यन्नं वस्त्रं च तापयेत् सौवर्णरौप्यदानं च
कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम् अस्य स्तोत्रस्य माहात्म्य द्राहुत्पीडा विनश्यति रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः अबाहुश्चान्तरिक्षस्थः सराहु प्रियतां मम। श्रीकेतुस्तोत्रम्। संहिकेयो धूमनाम दीर्घांगो बहुरूपवान् स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रह शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तम केतूनाञ्चारुनामानि कथितानि मया तव केतुप्रीतिकरण्याहु पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिता पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विज धनं धान्यं धरान् धर्मं कीर्तिर्मायुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्दे नतिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददते ध्रुवं दुःस्वप्ननाशनाः सर्वे जातिश्रेष्ठप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः। श्रीनवग्रहस्तोत्रम्। भासवान् मे भासयेत् तत्त्वं चन्द्रश्चाहलात्कृत् भवेत् मङ्गलो मङ्गलं दद्यात् बुधस्य बुधतां दिशेत् गुरुर्मे गुरुतां दद्यात् कविश्च कवितां दिशेत् शनिश्च सम्प्रापयतु केतुः केतुं जयेर्पयेत् राहुर्मे राहेद्रोगं ग्रहा सन्तु करग्रहा नवं नवं ममैश्वर्यं दिशन्त्वेति नवग्रहा शनिदिनमणिः सूनो हेनैकगुणसन्मणे अरिष्टं हरिमेभीष्टं कुरु मां कुरु सङ्कटम्। ॐ शनैश्चरः स्वधाकारी छायाभूसूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशे स्थानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्तवात् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजं प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनेः स्तवं तस्य सर्वे ग्रहा साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुस्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहं नमस्ते सर्वभक्षाय घोररूपाय वै नमः त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः मर्त्यलोके भवान् प्रीतः संसारजनतारकः कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद्भस्मी भवन्ति क्षणमात्रकम् धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः क्रूरग्रहस्तथा भीमो
यमरूपो महाबलः यस्य स्थाने पंचमेपि षष्ठे चैव तृतीयके दशमेकादशे चैव तस्य श्रेयः करोत्यलम् अन्नं खड्गं च यद्दत्तं राहवे शुभफलप्रदम् पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत् कृमिकीटपतङ्गेषु चरन्तं सचराचरं गोदानं भूमिदानं च ह्यन्नं वस्त्रं च तापयेत् सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात् एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम् अस्य स्तोत्रस्य माहात्म्य द्राहुत्पीडा विनश्यति रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः अबाहुश्चान्तरिक्षस्थः सराहु प्रियतां मम। श्रीकेतुस्तोत्रम् संहिकेयो धूमनाम दीर्घांगो बहुरूपवान् स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रह शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तम केतूनाञ्चारुनामानि कथितानि मया तव केतुप्रीतिकरण्याहु पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिता पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विज धनं धान्यं धरान् धर्मं कीर्तिर्मायुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देन तिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददते ध्रुवं दुःस्वप्ननाशनाः सर्वे जातिश्रेष्ठप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः। श्रीनवग्रहस्तोत्रम् भासवान् मे भासयेत् तत्त्वं चन्द्रश्चाहलात्कृत् भवेत् मंगलो मंगलं दद्यात् बुधस्य बुधतां दिशेत् गुरुर्मे गुरुतां दद्यात् कविश्च कवितां दिशेत् शनिश्च सम्प्रापयतु केतुः केतुं जयेर्पयेत् राहुर्मे राहेद्रोगं ग्रहा सन्तु करग्रहा नवं नवं ममैश्वर्यं दिशन्त्वेति नवग्रहा शनिदिनमणिः सूनो येनैकगुणसन्मणे अरिष्टं हरिमेभीष्टं कुरु मां कुरु सङ्कटम् ॐ शनैश्चरः स्वधाकारी छायाभूसूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशे स्थानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्तवात् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम् प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनेः स्तवं तस्य सर्वे ग्रहा साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुस्तोत्रम् नमस्ते दैत्यरूपाय
देवारिं प्रणमाम्यहम्। नमस्ते सर्वभक्षाय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः। मर्त्यलोके भवान् प्रीतः संसारजनतारकः। कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद्भस्मी भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः। क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशे चैव तस्य श्रेयः करोत्यलम्। अन्नं खड्गं च यद्दत्तं राहवे शुभफलप्रदम्। पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्। कृमिकीटपतङ्गेषु चरन्तं सचराचरं। गोदानं भूमिदानं च ह्यन्नं वस्त्रं च तापयेत्। सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात्। एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम्। अस्य स्तोत्रस्य माहात्म्यं राहुत्पीडा विनश्यति। रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः। अबाहुश्चान्तरिक्षस्थः स राहुः प्रियतां मम। श्रीकेतुस्तोत्रम्। संहिकेयो धूमनाम दीर्घांगो बहुरूपवान्। स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः। शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तमा। केतूनां चारुनामानि कथितानि मया तव। केतुप्रीतिकरण्याहु पुत्रसम्पत्प्रदानि च। नवग्रहाणामेते वै स्तवाः सर्वे निरूपिता। पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः। नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः। प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विजा। धनं धान्यं धरां धर्मं कीर्तिर्मायुर्यशः श्रियं। पुत्रान् पौत्रान् शुभां भार्यां गोविन्दे नतिमुत्तमाम्। अन्तकाले च गङ्गायां मरणं ददते ध्रुवम्। दुःस्वप्ननाशनाः सर्वे जातिश्रेष्ठप्रसाधकाः। पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः। श्रीनवग्रहस्तोत्रम्। भासवान् मे भासयेत् तत्त्वं चन्द्रश्चाहलात्कृत् भवेत्। मङ्गलो मङ्गलं दद्यात् बुधस्य बुधतां दिशेत्। गुरुर्मे गुरुतां दद्यात् कविश्च कवितां दिशेत्। शनिश्च सम्प्रापयतु केतुः केतुं जयेर्पयेत्। राहुर्मे राहेद्रोगं ग्रहाः सन्तु करग्रहाः। नवं नवं ममैश्वर्यं दिशन्त्वेति नवग्रहाः। शनिदिनमणिः सूनो ह्येनैकगुणसन्मणे। अरिष्टं हरिमेभीष्टं कुरु मां कुरु सङ्कटम्। ॐ शनैश्चरः स्वधाकारी छायाभूसूर्यनन्दनः। मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः। ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः। द्वादशे स्थानि नामानि त्रिसन्ध्यं यः पठेन्नरः। तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च। सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः। छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान्। एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः। एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टमगतोऽप्येष
भवेदेकादशस्तवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम् प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनेः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुस्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम्। नमस्ते सर्वभक्षाय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः। मर्त्यलोके भवान् प्रीतः संसारजनतारकः। कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद्भस्मी भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः। क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशे चैव तस्य श्रेयः करोत्यलम्। अन्नं खड्गं च यद्दत्तं राहवे शुभफलप्रदम्। पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्। कृमिकीटपतङ्गेषु चरन्तं सचराचरं। गोदानं भूमिदानं च ह्यन्नं वस्त्रं च तापयेत्। सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात्। एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम्। अस्य स्तोत्रस्य माहात्म्यं द्राहुत्पीडा विनश्यति। रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः। अबाहुश्चान्तरिक्षस्थः स राहुः प्रियतां मम। श्रीकेतुस्तोत्रम्। संहिकेयो धूमनाम दीर्घांगो बहुरूपवान्। स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः। शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तमा। केतूनां चारुनामानि कथितानि मया तव। केतुप्रीतिकरण्याहु पुत्रसम्पत्प्रदानि च। नवग्रहाणामेते वै स्तवाः सर्वे निरूपिता। पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः। नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विजा। धनं धान्यं धरां धर्मं कीर्तिर्मायुर्यशः श्रियं। पुत्रान् पौत्रान् शुभां भार्यां गोविन्दे नतिमुत्तमाम्। अन्तकाले च गङ्गायां मरणं ददते ध्रुवम्। दुःस्वप्ननाशनाः सर्वे जातिश्रेष्ठप्रसाधकाः। पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः। श्रीनवग्रहस्तोत्रम्। भासवान् मे भासयेत् तत्त्वं चन्द्रश्चाहलात्कृत् भवेत्। मङ्गलो मङ्गलं दद्यात् बुधस्य बुधतां दिशेत्। गुरुर्मे गुरुतां दद्यात् कविश्च कवितां दिशेत्। शनिश्च सम्प्रापयतु केतुः केतुं जयेर्पयेत्। राहुर्मे राहेद्रोगं ग्रहाः सन्तु करग्रहाः। नवं नवं ममैश्वर्यं दिशन्त्वेति नवग्रहाः। शनिदिनमणिः सूनो येनैकगुणसन्मणे। अरिष्टं हरिमेभीष्टं कुरु मां कुरु सङ्कटम्। ॐ शनैश्चरः स्वधाकारी छायाभूसूर्यनन्दनः। मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः। ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः। द्वादशे स्थानि नामानि त्रिसन्ध्यं यः पठेन्नरः
तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः। छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान्। एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः। एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्तवात्। शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम्। प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनेः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः। इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुस्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम्। नमस्ते सर्वभक्षाय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः। मर्त्यलोके भवान् प्रीतः संसारजनतारकः। कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद्भस्मी भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः। क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशे चैव तस्य श्रेयः करोत्यलम्। अन्नं खड्गं च यद्दत्तं राहवे शुभफलप्रदम्। पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्। कृमिकीटपतङ्गेषु चरन्तं सचराचरं। गोदानं भूमिदानं च ह्यन्नं वस्त्रं च तापयेत्। सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात्। एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम्। अस्य स्तोत्रस्य माहात्म्य द्राहुत्पीडा विनश्यति। रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः। अबाहुश्चान्तरिक्षस्थः स राहुः प्रियतां मम। श्रीकेतुस्तोत्रम्। संहिकेयो धूमनाम दीर्घांगो बहुरूपवान्। स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः। शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तम। केतूनां चारुनामानि कथितानि मया तव। केतुप्रीतिकरण्याहु पुत्रसम्पत्प्रदानि च। नवग्रहाणामेते वै स्तवाः सर्वे निरूपिता। पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः। नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विज। धनं धान्यं धरान् धर्मं कीर्तिर्मायुर्यशः श्रियं। पुत्रान् पौत्रान् शुभां भार्यां गोविन्देन तिमुत्तमाम्। अन्तकाले च गङ्गायां मरणं ददते ध्रुवम्। दुःस्वप्ननाशनाः सर्वे जातिश्रेष्ठप्रसाधकाः। पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः। श्रीनवग्रहस्तोत्रम्। भासवान् मे भासयेत् तत्त्वं चन्द्रश्चाहलात्कृत् भवेत्। मङ्गलो मङ्गलं दद्यात् बुधस्य बुधतां दिशेत्। गुरुर्मे गुरुतां दद्यात् कविश्च कवितां दिशेत्। शनिश्च सम्प्रापयतु केतुः केतुं जयेर्पयेत्। राहुर्मे राहेद्रोगं ग्रहाः सन्तु करग्रहाः। नवं नवं ममैश्वर्यं
दिशन्त्वेति नवग्रहा शनिदिनमणिः सूनो येनैकगुणसन्मणे अरिष्टं हरिमेभीष्टं कुरु मां कुरु संकटम्। ॐ शनैश्चरः स्वधाकारी छायाभूसूर्यनन्दनः मार्तण्डजो यमः शौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णोऽञ्जनद्युतिः द्वादशे स्थानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः। एतानि शनिनामानि यः पठेत् प्रयतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्तवात्। शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम्। प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनेः स्तवं तस्य सर्वे ग्रहा साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुस्तोत्रम्। नमस्ते दैत्यरूपाय देवारिं प्रणमाम्यहम्। नमस्ते सर्वभक्षाय घोररूपाय वै नमः। त्वं ब्रह्मा वरुणो देवस्त्वं विष्णुस्त्वं हरिः शिवः। मर्त्यलोके भवान् प्रीतः संसारजनतारकः। कूटपर्वतदुर्गाणि नगराणि पुराणि च यस्य क्रोधवशाद्भस्मी भवन्ति क्षणमात्रकम्। धूम्रवर्णो भवान् राहु रक्ताक्षः पिङ्गलोपमः। क्रूरग्रहस्तथा भीमो यमरूपो महाबलः। यस्य स्थाने पञ्चमेऽपि षष्ठे चैव तृतीयके दशमेकादशे चैव तस्य श्रेयः करोत्यलम्। अन्नं खड्गं च यद्दत्तं राहवे शुभफलप्रदम्। पृथिव्यां ब्रह्मपीडां च गोपीडां तन्निवारयेत्। कृमिकीटपतङ्गेषु चरन्तं सचराचरं। गोदानं भूमिदानं च ह्यन्नं वस्त्रं च तापयेत्। सौवर्णरौप्यदानं च कन्यादानं च तत्क्षणात्। एतद्दानं च सम्पूर्णं राहुमोक्षकरं नृणाम्। अस्य स्तोत्रस्य माहात्म्य द्राहुत्पीडा विनश्यति। रक्ताक्षो धूम्रवर्णाभो विजितारिर्महाबलः। अबाहुश्चान्तरिक्षस्थः स राहुः प्रियतां मम। श्रीकेतुस्तोत्रम्। संहिकेयो धूमनाम दीर्घाङ्गो बहुरूपवान्। स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः। शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तम। केतूनां चारुनामानि कथितानि मया तव। केतुप्रीतिकरण्याहुः पुत्रसम्पत्प्रदानि च। नवग्रहाणामेते वै स्तवाः सर्वे निरूपिता। पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः। नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः। प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विज। धनं धान्यं धरान् धर्मं कीर्तिर्मायुर्यशः श्रियं। पुत्रान् पौत्रान् शुभां भार्यां गोविन्दे नतिमुत्तमाम्। अन्तकाले च गङ्गायां मरणं ददते ध्रुवम्। दुःस्वप्ननाशनाः सर्वे ज्ञातिश्रेष्ठप्रसाधकाः। पितॄणां प्रीतिदा एते
नवग्रहमहास्तवाः श्रीनवग्रहस्तोत्रम् भासवान्मे भासयेत्तत्त्वं चन्द्रश्चाहलात्कृत् भवेत् मङ्गलो मङ्गलं दद्यात् बुधस्य बुधतां दिशेत् गुरुर्मे गुरुतां दद्यात् कविश्च कवितां दिशेत् शनिश्च सम्प्रापयतु केतुः केतुं जयेर्पयेत् राहुर्मे राहेद्रुगं ग्रहाः सन्तु करग्रहा नवं नवं ममैश्वर्यं दिशन्त्वेति नवग्रहा शनिदिनमणिः सूनो येनैकगुणसन्मणे अरिष्टं हरिमेभीष्टं कुरु मां कुरु सङ्कटम्।